దాని కింద వద్దు. ఇప్పుడు ఏప్రిల్ నుంచి ఎప్పుడు సార్ అయితే తీసుకుందా? ఏ మంత్ నుంచి? నవంబర్ నుంచి బాబు, నవంబర్ నుంచి తీసుకున్నానంటే రాయండి. ఇలాగా రిసీవ్డ్ సో మచ్ అమౌంట్ ఇది క్లియర్ చేసేస్తాను 21. మంచిది. ఇప్పుడు మన వ్యాన్ వెళ్ళిందంట, ఆ జీపు వెళ్ళలేదంట, మన వ్యానే పోయింది. 9,000 కూర్చొని లెక్క పెట్టుకుని మీరు ఎక్కడ కూర్చొని చేసుకుని 629,000 చెప్తాను. అక్కడ 5,000 కింద ఒక 10,000 కూర్చొని అంతే కదా, అట్లా తీసుకెళ్ళి ఇవ్వలేం కదా. అచ్యుతుడే మౌడాయే అరివరుక్మణికి శోభాని శోభాని శోభాని.
दधातन महेरणाय चक्षसे यो वस्सिवतमो रसः तस्य भाजयते हनः सुधीरिव मातरः तस्मारङ्गमामवः यस्य क्षयाय जिन्वता आपो जनयता जनः ॐ भूर्भुवस्सुवो भूर्भुवस्सुवो भूर्भुवस्सुवः ॐ ह्रीं श्रीं हिरण्यवर्णां हरिणीं सुवर्णरसां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपक्वये श्रीर्मादेवीर्षिताम् आंसोऽस्मितां हिरण्यप्राकाराम् आस्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिवोपक्वये श्रियम् चन्द्रां प्रवासां यशसा ज्वलन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्मेधस्य तां कामृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च वाग्या लक्ष्मीः उपैतु मां देव सह कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे शुद्धिपासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहं वाचस्पत्यमसीमहि पशूनां रूपमन्यस्य मयि श्रीक्षयतां यशः कर्तवेन प्रजा भूता मयि सम्भवकर्तमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आवसृजन्तु सिद्धानि चित्रे तव समे गृहे निजदेवी मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यत्करिणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीं नरवगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्वान् विन्देयं पुरुषानहम् ॐ महालक्ष्म्यै विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो तुल्यं त्रिलोकीं प्रसितुमतिरसान्विश्रुता किं न जिह्वाः किं वा कृष्णाङ्घ्रिपद्मद्युतिभिररुणिता विष्णुपद्या पदव्यः प्राप्ता सन्ध्या स्मरारेः स्वयमुदरुतिभिः तिस्रैद्यूह्यमाना देवैर्देव्या त्रिशूलक्षतमैषदृशो रक्तधाराजयन्ती मृत्योस्तुल्यं त्रिलोकीं प्रसितुमतिरसान्विश्रुता किं नु जिह्वाः किं वा कृष्णाङ्घ्रिपद्मद्युतिभिररुणिता विष्णुपद्या पदव्यः प्राप्ता सन्ध्या स्मरारेः स्वयमुदरुतिभिः तिस्रैद्यूह्यमाना देवैर्देव्या त्रिशूलक्षतमैषदृशो रक्तधाराजयन्ती मृत्योस्तुल्यं त्रिलोकीं प्रसितुमतिरसान्विश्रुता किं नु जिह्वाः किं वा कृष्णाङ्घ्रिपद्मद्युतिभिररुणिता विष्णुपद्या पदव्यः प्राप्ता सन्ध्या स्मरारेः स्वयमुदनुतिभिः तिस्रैद्यूह्यमाना देवैर्देव्या त्रिशूलक्षतमैषदृशो रक्तधाराजयन्ती मृत्योस्तुल्यं त्रिलोकीं प्रसितुमतिरसान्विश्रुता किं नु जिह्वाः किं वा कृष्णाङ्घ्रिपद्मद्युतिभिररुणिता विष्णुपद्या पदव्यः प्राप्ता सन्ध्या स्मरारेः स्वयमुदनुतिभिः तिस्रैद्यूह्यमाना देवैर्देव्या त्रिशूलक्षतमैषदृशो रक्तधाराजयन्ती मृत्योस्तुल्यं त्रिलोकीं प्रसितुमतिरसान्विश्रुता किं नु जिह्वाः किं वा कृष्णाङ्घ्रिपद्मद्युतिभिररुणिता विष्णुपद्या पदव्यः प्राप्ता सन्ध्या स्मरारेः स्वयमुदरुतिभिः तिस्रैद्यूह्यमाना देवैर्देव्या त्रिशूल
रक्षतमहिषजुषो रक्तधारा जयन्ती मृत्योस्तुल्यं त्रिलोकीं प्रसितुमतिरसान् विस्मृतात् किं न जिह्वाः किं वा कृष्णां पद्मज्युतिभिररुणिता विष्णुपद्या पदव्यः प्राप्ता सन्ध्या स्मरारेः स्वयमुदनुदिभिः तिस्रैत्यूह्यमाना देवैर्देव्यास्त्रिसूरक्षतमहिषजुषो रक्तधारा जयन्ती मृत्योस्तुल्यं त्रिलोकीं प्रसितुमतिरसान् विस्मृतात् किं न जिह्वाः किं वा कृष्णां पद्मज्युतिभिररुणिता विष्णुपद्या पदव्यः प्राप्ता सन्ध्या स्मरारेः स्वयमुदनुदिभिः तिस्रैत्यूह्यमाना देवैर्देव्यास्त्रिषु रक्षतमहिषजुषो रक्तधारा जयन्ती मृत्योस्तुल्यं त्रिलोकीं प्रसितुमतिरसान् विस्मृताः किं न जिह्वाः किं वा कृष्णां पद्मज्युतिभिररुणिता विष्णुपद्या पदव्यः प्राप्ता सन्ध्या स्मरारेः स्वयमुदनुदिभिः तिस्रैत्यूह्यमाना देवैर्देव्यास्त्रिषु रक्षतमहिषजुषो रक्तधारा जयन्ती ஸ்ரீசைலம்னு வந்து கல்கத்தா போகிறதுனால இந்த பக்கம் நாங்கள் பொட்டி கொஞ்சம் இருக்கேன். ஒன்று மணி ஓட்ட போட देवीमुपह्वये श्रीर्मादेवीशताम् कांसोऽस्मितां हिरण्यप्राकाराम् आर्द्रां ज्वलन्तीं दृष्टां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजिष्ठामुदाराम् तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्येण तां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसा नुदन्तु मायां हरायाश्च भाव्या लक्ष्मीः उपैतु मां देव सकर्कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे शुद्धिपासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् निर्मुद मे गृहात् रन्ध्रद्वारां दुरादर्शां नित्यपुष्टां करीषिणीः उपमन्यस्य मयि श्रीश्रयतां यशानि चिक्लीतवस मे गृहे निजदेवी मातरं श्रियं वासय मे पुरे आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यः करणीं यष्टिं पिङ्गळां पद्ममालिनीं
चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीं मनमगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्मान् विन्देयं पुरुषानहम् ॐ महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ॐ ह्रीं कामदेवाय विद्महे पुष्पबाणाय धीमहि तन्नो अनङ्गः प्रचोदयात् ॐ तस्य पितृवरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवस्सुवः ॐ तस्य पितृवरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवस्सुवः ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवस्सुवः ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवस्सुवः ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवस्सुवः ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवस्सुवः ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवस्सुवः ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् भूर्भुवस्सुवः ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्
चक्षुरुन्मीलितं येन तस्मै श्री सद्गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री सद्गुरवे नमः। शुक्लां वरदरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। आधारशक्तिकमलासनाय नमः। ॐ अनन्तासनाय नमः। ॐ विमलासनाय नमः। ॐ कमलासनाय नमः। ॐ पद्मासनाय नमः। ॐ पृथ्वीत्वया धृता लोका देवी त्वं विष्णुना धृता त्वं च धारय मां नित्यं पवित्रं पुरुषासनम्। ॐ ह्रः हस्ताय फट्। ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः हंस शिवः सोऽहं स्वरूपनिरूपणहेतवे श्रीगुरवे नमः। श्रीपूर्णानन्दनाथ श्रीपादुकां पूजयामि नमः। ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः सोऽहं हंस शिवः स्वच्छप्रकाशविमर्शहेतवे श्रीपरमगुरवे नमः। श्री ओंकारानन्दनाथ श्रीपादुकां पूजयामि नमः। ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः हंस शिवः सोऽहं हंस शिवः स्वात्मारामविलीन पञ्चरतेजसे श्रीपरमेष्टि गुरवे नमः। श्रीविद्यानन्दनाथ श्रीपादुकां पूजयामि नमः। ॐ गुरुभ्यो नमः। ॐ गङ्गणपतये नमः। ॐ वास्तुपुरुषाय नमः। ॐ वास्वधीशाय ब्रह्मणे नमः। ॐ रक्तद्वादशशक्तियुक्ताय द्वीपनादाय नमः। अस्मिन् क्षेत्रे द्वीपनाद निर्विघ्नं सिद्धिहेतवे श्रीसूक्तविधानेन श्रीमहालक्ष्मी पूजार्थम् अनुज्ञां दातुमर्हसि। ॐ अवगर्भन्तु ते भूता ये भूता भुवि संस्थिताः ये भूता विघ्नकर्तारः ते नश्यन्तु शिवाज्ञया ते नश्यन्तु शिवाज्ञया ते नश्यन्तु शिवाज्ञया। ह्रीं श्रीं हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः श्रीमहालक्ष्मीम् अस्मिन् मङ्गलसूत्रे आवाहयामि नमः। आवाहिता भव स्थापिता भव सन्निधापिता भव सन्निरुद्धा भव सम्मुखीकृता भव अवकुण्ठिता भव प्रार्थिता भव प्रार्थनां समर्पयामि नमः। स्वागतं जननी कुशलं मातः स्वागतमस्तु सुस्वागतमस्तु अस्मिन् मङ्गलसूत्रे सुखी भव स्थिरा भव वरदा भव सुप्रसन्ना भव सन्तुष्टा भवतु। आवह जातवेदो लक्ष्मीम् अनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम्। श्रीमहालक्ष्म्याः आसनं समर्पयामि नमः। पादयोः पाद्यं समर्पयामि नमः। चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवदृष्टामुदारां तां पद्मिनीं शरणमां प्रपद्ये अलक्ष्मीर्मेनस्य तां त्वां वृणे। श्रीमहालक्ष्म्याः आचमनीयं समर्पयामि नमः। आदित्यवर्णे तपसो विजातो वनस्पतिस्तव वृक्षोदनिर्वः तस्य फलानि तपसानुसन्तु मायान्तरायाश्च बाह्या लक्ष्मीः। श्रीमहालक्ष्म्याः मधुपक्वं समर्पयामि नमः। मधुपक्वानन्तरं पुनराचमनीयं समर्पयामि नमः। उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्ति राष्ट्रे कीर्तिवृद्धिं ददातु मे। श्री
श्रीमहालक्ष्म्याः स्नानं समर्पयामि नमः। कृत्पिपासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् निर्मलमेजुरात्। श्रीमहालक्ष्म्याः वस्त्रं समर्पयामि नमः। गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां स्वामिभोपक्वये श्रियम्। श्रीमहालक्ष्म्याः आभरणान् समर्पयामि नमः। मनसः काममापूतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीशयरां यशः। श्रियं वासय मे कुले मातरं पद्ममालिनीम्। श्रीमहालक्ष्म्याः पुष्पाणि पूजयामि नमः। वस्त्रजन्तु स्निग्धानि चिक्लीतवशमे गृहे निज देवी मातरं श्रियं वासय मे कुले। श्रीमहालक्ष्म्याः धूपमाघ्रापयामि नमः। आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः। श्रीमहालक्ष्म्याः प्रत्यक्षदीपं सन्दर्शयामि नमः। आर्द्रां यत्करिणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः। श्रीमहालक्ष्म्याः नैवेद्यं निवेदयामि नमः। तां मावह जातवेदो लक्ष्मीम् अनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्वान् विन्देयं पुरुषानहम्। श्रीमहालक्ष्म्याः कर्पूरदिव्यनीराञ्जनं सन्दर्शयामि नमः। ॐ सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते। ॐ शरणागतदीनार्थ परित्राणपरायणे सर्वस्यार्तिहरे देवी नारायणि नमोऽस्तुते। ॐ सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यः त्राहिनो देवी दुर्गे देवी नमोऽस्तुते। ह्रीं चालयामि चामरेण वीचयामि नृत्यं दर्शयामि गीतं श्रावयामि अश्वान् आरोहयामि नमः। गजान् आरोहयामि नमः। आन्दोलिकान् आरोहयामि नमः। समस्तराजोपचारां शक्त्युपचारां भक्त्युपचारां समर्पयामि नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। श्रीपराम्बिकाय नमः। ओम नमो गुरुभ्यो गुरुपादुकाभ्यो नमः परेभ्यः परपादुकाभ्यः आचार्य पूर्णान्तपादुकाभ्यो नमो लक्ष्मीपरिपादुकाभ्यः। ओम आचम्य केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा। ओम केशवाय नारायण भगवन् विष्णु शंकर सार्वजनिक स्थापितो शुक्लां वरधरं विष्णुं ध्यायेत् सर्वविघ्नोपशान्तये। ओम ममो वाक्परमेश्वरं शुभे सोहनमोहते अद्य ब्रह्मणः द्वितीयपरार्थे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोर्दक्षिणभागे
श्रीशैल संहाक्षेत्रे सद्गुरु देवता चरणधनिनो कृष्णानदीतीरे मम गुरुवाश्रमो अस्मिन् वर्तमानव्यवहारिकप्रमाणेन सातृनाम संवत्सरे उत्तरायणे दशरथ ऋतौ माघमासे कृष्णपक्षे त्रयोदश्यां वासरः वासरस्तु भृगुवासरे शुभनक्षत्र शुभयोग शुभकर्णयोगविशिष्टायां सुगधौ मम उपाससमस्तुरस्वरा सुगमे स्वमुद्रसेवनमेश्वरपत्यर्थं सारस्वतगोत्रस्य शिवरामकृष्णनामदेवस्य ॐ धर्मपत्नीसमेतस्य मम जन्मभ्यासात् जन्मप्रथमस्य दक्षिणपर्यन्तं जागरस्वप्नसुषुप्ति अवस्थातु मनोवाक्काय कर्मेन्द्रियज्ञानेन्द्रियव्यापारैश्च संभवितानां कामक्रोधलोभमोह मदमात्सर्यादिभिः तक्षुश्रोतजिह्वाघ्राणवाक्पादपाणिपायुरूपतैः मनोबुद्ध्यङ्गाचित्तैः श्रीरेण च आद्यदानां मया अकालक्षौरक्रिय अकालान्नभोजन अकालसंसर्गादि अपचारजनितमहापातकनिवारणार्थं मम नित्यनैमित्तिकसदाचारयोग्यतासिद्ध्यर्थं मम जन्मलग्न जन्मनक्षत्र जन्मराशिवशात् नामनक्षत्र नामराशिवशात् जन्मानुजन्म त्रिजन्मनक्षत्रवशात् जन्मलग्नादिषड्वर्गवशात् महादशान्तरदश अन्तरान्तरदश सूक्ष्मदश प्राणदशावशात् कालचक्रवशात् प्राप्त सकलारिष्ठ परिहारार्थम् आदित्यादि नवग्रहेषु ये ग्रहाः अरिष्टस्थानेषु स्थिताः तैः ग्रहैः क्रियमाण करिष्यमाण सूचित भावित आगामी परिवर्तमान दुष्टारिष्ट निवृत्तिद्वारा उभयकादश स्थान प्रवाप्त्यर्थम् ॐ श्री सद्गुरुदेवता शरणसन्निधौ मम षष्ठभिर्भूति परिपूर्तेन सम्पूर्णेन नूतन कल्याण विवाहम् अहं प्रत्यगरिष्ये ॐ गणानां त्वा हवामहेकविनामसमर्थमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानस्रोमन्नोतभिश्चिरसारणं श्रीमहागणपतये नमः। కాదు
అమ్మా ఒక్క నిమిషం.
మీరే మంచి ఎర్ర టబ్బాయి పట్టుకొస్తే మాధవి పెండికి మళ్ళీ మాలతి మందారం పేరంటాడు మాధవి పెండికి మళ్ళీ మాలతి మందారం పేరంటాడు కొమ్మ కొమ్మ కొగ సన్నాయి రెమ్మ రెమ్మ గగవాయి కొమ్మ కొమ్మ కొగ సన్నాయి రెమ్మ రెమ్మ గగవాయి కొమ్మ రెమ్మ కలసి మామిడి చూరంతా కొమ్మ రెమ్మ కలసి మామిడి చూరంతా ఒకటే హాయి అశ్రునకి చాలయ మంత్రకమైతే నందనముల పందిరి అయితే మశునకి చాలయ మంత్రకమైతే మాధవీరటకు మాధవ దేవుడు మగన సూత్రం కడతాడు నలదకు మాధవీలతకు మాధవ దేవుడు మంగళ సూత్రం కట్టాడు కనబట్టదు